श्रीनटराजस्तोत्रम्। सदञ्चितमुदञ्चितनिकुञ्जितपदञ्जलझलं चलितमञ्जुकटकम् पतञ्जलिदृगञ्जनमनञ्जनमचञ्चलपदं जननभञ्जनकरम् कदम्बरुचिमम्भरवसं परममम्बुदकदम्बकविडम्बकगलम् चिदम्बुधिमणिं भुदहृदम्बुजरविं परचिदम्बरनटं हृदि भज हरं त्रिपुरभञ्जनमनन्तकृतकङ्कणमखण्डदयमन्तरहितं विरिञ्चि सुरसंहति पुरन्धरविचिन्तितपदं तरुणचन्द्रमकुटम् परं पदविखण्डितयमं भसितमण्डिततनुं मदनवञ्चनपरम् चिरन्तनमं प्रणवसञ्चितनिधिं परचिदम्बरनटं हृदि भज अवन्तमखिलं जगदभङ्गगुणतुङ्गममतं धृतविधुं सुरसरित् तरङ्गनिकुरुम्बधृतिलम्पटजटं शमणदम्भसुहरं भवहरम् शिवं दशदिगन्तरविजृम्भितकरं करलसन्मृगशिशुं पशुपतिम् हरं शशिधनञ्जयपतङ्गनयनं परचिदम्बरनटं हृदि भज अनन्तनवरत्नविलसत्कटककिङ्किणिझलञ्झलझलं झलरवम् मुकुन्दविधिहस्तगतमत्तललयध्वनिधिमिधिमितनर्तनपदम् शकुन्तरथबर्हिरतनन्दिमुखभृङ्गिरिटिशङ्खनिकटं भयहरम् सनन्दसनकप्रमुखवन्दितपदं परचिदम्बरनटं हृदि भज अनन्तमहसं त्रिदशवन्द्यचरणं मुनिहृदन्तरवसन्तममलम् कबन्धवियदिन्द्ववनिगन्धवहवह्निमखबन्धुरविमञ्जुवपुषम् अनन्तविभवं त्रिजगदन्तरमणिं त्रिनयनं त्रिपुरखण्डनपरम् सनन्दमुनिवन्दितपदं सकरुणं परचिदम्बरनटं हृदि भज अचिन्त्यमलिवृन्दरुचिबन्धुरगलं कुरितकुन्दनिकुरुम्भधवलम् मुकुन्दसुरवृन्दबलहन्तृकृतवन्दनलसन्तमहिकुण्डलधरम् अकम्पमनुकम्पितरतिं सुजनमङ्गलनिधिं गजहरं पशुपतिम् धनञ्जयनुतं प्रणतरञ्जनपरं परचिदम्बरनटं हृदि भज परं सुरवरं पुरहरं पशुपतिं जनितदन्तिमुखषण्मुखममुम् मृढं कनकपिङ्गलजटं सनकपङ्कजरविं सुमनसं हिमरुचिम् असङ्घमनसं जलधिजन्मगरलं कवलयन्तमतुलं गुणनिधिम् सनन्दवरदं शमितमिन्दुवदनं परचिदम्बरनटं हृदि भज अजं क्षितिरथं भुजगपुङ्गवगुणं कनकशृङ्गिधनुषं करलसत् कुरङ्गपृथुटङ्कपरशुं रुचिरकुङ्कुमरुचिं डमरुकञ्च ददतम् मुकुन्दविशिखं नमदवन्ध्यफलधं निगमवृन्दतुरगं निरुपमम्
सचण्डिकममुं झटिति संहृतपुरं परचिदम्बरनटं हृदि भज आनङ्गपरिपन्थिनमजं क्षितिधुरन्धरमलं करुणयन्तमखिलम् ज्वलन्तमनलं दधतमन्तकरिपुं सततमिन्द्रसुरवन्दितपदम् उदञ्छदरविन्दकुलबन्धुशतबिम्बरुचिसंहति सुगन्धिवपुषम् पतञ्जलिनुतं प्रणवपञ्जरशुकं परचिदम्बरनटं हृदि भज इति स्तवममुं भुजगपुङ्गवकृतं प्रतिदिनं पठति यः कृतमुखः सदः प्रभुपदद्वितयदर्शनपदं सुललितं चरणशृङ्गरहितं सरः प्रभवसम्भव हरित्पतिहरिप्रमुख दिव्यनुतशङ्करपदम् स गच्छति परन्नतु जनोर्जलनिधिं परमदुःखजनकं दुरितदम् इति श्रीपतञ्जलिमुनिप्रणीतं चरणशृङ्गरहित नटराजस्तोत्रं सम्पूर्णम्।